कामात्मानः स्वर्गपराः कामात्मानः स्वर्गपराः कामात्मानः स्वर्गपराः कामात्मानः स्वर्गपराः जन्म कर्म फलप्रदाम् जन्म कर्म फलप्रदां जन्म कर्म फलप्रदां जन्म कर्म फलप्रदां क्रिया कामात्मानः स्वर्गपराः जन्म कर्म फलप्रदाम् कामात्मानः स्वर्गपराः जन्म कर्म फलप्रदां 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 क्रिया विशेषबहुलाम् क्रियाविशेषबहुलां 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 भोगैश्वर्यगतिं प्रति भोगैश्वर्यगतिं प्रति भोगैश्वर्यगतिं प्रति भोगैश्वर्यगतिं प्रति क्रिया विशेषबहुलाम् भोगैश्वर्यगतिं प्रति क्रियाविशेषबहुलां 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 भोगैश्वर्यगतिं प्रति कामात्मानः स्वर्गपराः जन्म कर्म फलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति कामात्मानः स्वर्गपराः जन्म कर्म फलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति